எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராம் இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம் வேத பிரச்சாரம்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமைச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே ஹர ஹர மகாதேவ. अथ षष्ठाष्टके अष्टमोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। सोमः पुनानः पुनानो अर्षति अर्षति सहस्राधारः सहस्राधारो अत्याभिः सहस्राधारयते सहस्राधारः अत्याभिरित्यति अभिः वाजोरिन्द्रस्य इन्द्रस्य निष्कृतं निष्कृतमिति निःकृतं पवहमानमवस्यवः अवस्यवो विप्रं विप्रमभि अभिप्रगायत गायते गायत सुष्वानं देववीतये सुस्वानमिति सुस्वानं देववीतय इति देववीतये पवन्ते वाजः सातये वाजः सातये सोमाः वाजः सातय इति वाजः सातये सोमाः सहस्रः पाजसः सहस्रपादसजते सहस्रपादसः गृणाना देववीतये देववीतय इति देववीतये उतनाः नो वाजः सातये वाजः सातये पवस्व वाजः सातय इति वाजः सातये पवस्व बृहतीः बृहतीरिषाः इष इतीशाः युमदिन्दो युमदिति द्योमद् इन्दो सुवीर्यम् इन्दो इति इन्दो सुवीर्यपिते सुवीर्यम् तेनाः न सहस्रिणम् सहस्रिणम् रजिम् रजिम् पवन्तामा सुवीर्यम् आसुवीर्यम् सुवीर्यमिति सुवीर्यम् सुबाना देवासाः देवास इन्दवः इन्दव इति इन्दवः अत्या हियानाः हियानान न हेतृभिः हेतृभिरसृग्रम् हेतृभिरिति हेतृभिः असृग्रम् वाजः सातये वाजः सातय इति वाजः सातये विवारम् वारमव्यम् अव्यमाशवाः आशवयत्याशवाः वाश्रा अर्षन्ति अर्षन्ति इन्दवः इन्दवोभि अभिवत्सम् वत्सन्न न धेनवाः धेनवजति धेनवाः दधन्विरे गभस्त्योः गभस्त्योरिति गभस्त्योः जुष्ट इन्द्राय इन्द्राय मत्सरः मत्सरः पवमान पवमान कनिकृतत् कनिकृतदिति कनिकृतत् विश्वा अपद्विषाः द्विषो जहि जहि दिहि जहि अपघ्नन्तो अरावणः अपघ्नन्त यत्यापघ्नन्ताः अरावणः पवहमानाः पवहमानाः स्वदृशाः स्वदृशजति स्वः दृशाः यो न वृतस्य वृतस्य सीदत सीदतेति सीदत प्राशिष्यतत् अशिष्यतत् कविः अशिष्यतदित्याशिष्यतत् कविः सिन्धोः सिन्धोरोर्मौ ऊर्मावधि अधिश्रितः श्रित इति श्रितः कारम् बिभ्रत् बिभ्रत् पुरस्पृहम् पुरस्पृहमिति पुरस्पृहम् गिरायते यदि सबन्धवः
सबन्धवः पञ्च सबन्धव यति स बन्धवः पञ्चव्राताः व्राता अपस्यवाः अपस्यवयत्यापस्यवाः परिष्कृण्वन्ति धर्नसिम् परिकृण्वन्ति ते परिकृण्वन्ति धर्नसिमिति धर्नसिम् आदस्य अस्य शुष्मिनाः शुष्मिनो रसे रसे विश्वे विश्वे देवाः देवा अहमत्सत अमत्सतेत्यहमत्सत यदि गोभिः गोभिर्वसायते वसायतयते वसायते निरिणानोऽपि निरिणानयते निरिणानः विधावति धावति जहात् जहच्छर्याणि शर्याणि तान् वेति तान् वा अत्रासम् सञ्जिघ्नते जिघ्नते युजा युजेते युजा नप्तेभिर्यः यो विवस्वहतः विवस्वहतः शुभ्रः शुभ्रो न मा अहमृजे मामृजे युवा ममृजयते ममृजे युवेति युवा गाः कृण्वानः कृण्वानो न निर्निजम् निर्निजमिति निजम् अतिश्रुति श्रुतिरश्चता तिरश्चता गव्या गव्या जिहिगाति जिगात्यन्व्या अन्व्येत्यन्व्या भग्नुमिः यर्ति यर्ति यं विदे विदयते विदे अभिक्षिपाः क्षिपः समग्मत अग्मतमर्जयन्तेः मर्जयन्ते ऋषः ऋषस्पतिम् पतिमिति पतिम् पृष्ठा गृह्णत गृह्णत वाजिनाः वाजिनगते वाजिनाः परि दिव्यानि दिव्यानि मर्मृषत् मर्मृषद्विश्वानि विश्वानि सोमा सोमपार्थिव पार्थिवेति पार्थिव वसोऽनि याहि याह्यस्मयोः अस्मयरित्यस्मयोः एष धिया धिया याति यात्यन्व्या अन्व्याशूराः शूरो रथेभिः रथेभिराशुभिः आशुभिरित्याशुभिः गच्छन्निन्द्रस्य इन्द्रस्य निष्कृतम् निष्कृतमिति निःकृतम् एष पुरो धियायते धियायते बृहते धियायतजते धियायते बृहते देवता आहतये देवता आतय इति देवता आतये यत्रामृता आसः अमृता आस आसहते आसहत इत्यासहते एष हितः हितो विनीयते नीयतेऽन्तः अन्तः शुभ्रावहता अन्तरित्यन्तः शुभ्रावहता पथा शुभ्रवतेति शुभ्रावहता पथेति पथा यदि तुञ्जन्ति तुञ्जन्ति भूर्णायः भूर्णाय इति भूर्णायः एष शृङ्गाणि शृङ्गाणि दोधूपत् दोधूपच्छिशीते शिशीते योत्थ्याः योत्थ्यो वृषा वृषेति वृषा नृम्ना दधानः दधान ओजसा ओजसेत्योजसा एष रुक्मिभिः रुक्मिभिरीयते रुक्मिभिरिते रुक्मिभिः ईयते वाजी वाजी शुभ्रेभिः शुभ्रेभिरंशुभिः अंशुभिरित्यंशुभिः पतिः सिन्धूनाम् सिन्धूनाम् भवन्दिति भवन् एष वसूनि वसूनि पिब्दना पिब्दना परुषा परुषा यजिवान् यजिवानति यजिवानिति यजिवान् अतेत्यते अपशादे एषु शादे एषु गच्छति गच्छतीति गच्छति एतम् मृजन्ति मृजन्ति मर्ज्यम् उपद्रोणे एषु द्रोणे एष्वाजवाः आजवजत्याजवाः प्रचक्राणम् महीः प्रचक्राणमिति प्रचक्राणम् महीरिषाः इष इतीशाः एतमुत्यम् ऊङ्गित्यो यन्दश दशक्षिपाः क्षिपो मृजन्ति मृजन्ति सप्त सप्तधीतजाः धीतज इति धीतजाः स्वायुधम् मदिन्तहमम् स्वायुधमिति आयुधम् मदिन्ताममिति मदिन्तहमम् प्रते ते सोताराः सोतारा ओन्योः ओन्यो रसम् रसम् मदाय मदाय घृष्वाय घृष्वाय इति घृष्वाय सर्गो न तक्ति
शक्त्येताशः एताशयत्येताशः कृत्वा दक्षस्य रथ्यमपः अपोवसानम् वसानमन्धसा अन्धसेत्यन्धत गोषामन्वेषु गोसामिति गोसाम् अन्वेषु सश्चिमेति षश्चिम अनप्तमप्सु अप्सु दुष्टरम् अप्स्वित्यपसु दुष्टरम् सोमम् दुस्तरमिति दुस्तरम् सोमम् पवित्र आसृज सृजेति सृज पुनेः इन्द्राय पातहवे पाताव इति पातहवे प्रपोनानस्य पुनानस्य चेतसा सोमः पवित्रे अर्षतीत्यर्षति कृत्वा सधस्थमासहदत् सधस्थमिति सधास्थम् आसहदत् असददित्यासदत् कृत्वा त्वा नमो ओभिरिन्दावः नमो ओभिरिति नमाभिः इन्द्रसोमा असृक्षतेत्यासृक्षत भराय कारिण इति कारिणाः पुनानो रूपे अव्यये विश्वा अर्षन् अभिसृजाः सृज इति सृजाः शूरो न गोषो तिष्ठतीति तिष्ठति दिवो न सानो पिप्युषी धाराः सुतस्य वेधसाः वेधस इति वेधसाः वृथा पवित्रे अर्षतेत्यर्षते त्वं सोमविवर्षितम् तना विवर्षितमिति विपहाचितम् तना पुनान आयुष्वित्यायुषो अव्यो वारम् विधापसे धापसेति धापते प्रणिम्नेने एव सिन्धावः निम्नेने वेति निम्नेन इव सिन्धावो घ्नन्तो वृत्राणि भोर्णाय इति भोर्णायः सोमा असृग्रमाशवाः आशवयत्याशवाः अभिसोवानासाः सुवानास इन्दवो वृष्टजः पृथिवीमिवेति पृथिवीम् इव इन्द्रम् सोमा आसो अक्षरन्नित्यक्षरन् अत्योर्मिर्मत्सरः अत्योर्मिरित्यति ऊर्मिः मत्सरो मदः सोमः पवित्रे अर्षतेत्यर्षते विघ्नन् रक्षांसि विघ्नन्निति विघ्नन् रक्षांसि देवयुरिति देवायुः कलशेषु धावति पवित्रे परिषिच्यते सिच्यत इति सिच्यते उक्थैर्यज्ञेषु वर्धत इति वर्धते अतित्री सोमरोचना रोहन् न भ्राजसे दिवमिति दिवम् इष्णान् सूर्यन्न न चोदयः चोदय इति चोदयः अभिविप्राः अनूषतमूर्धन् यज्ञस्य कारव इति कारवाः चक्षासि प्रियमिति प्रियम् तमुत्वा ऊङ्गित्यो त्वा वाचिनम् नराः नरो धीभिर्विप्राः अवस्यवयत्यावस्यवाः वृजन्ति देवताः तज इति देवतातजे मधोद्धारामनो क्षरतीव्रः सधस्थमासहतः सधस्थमिति सधास्थम् आसहतः असद इत्यासदः चारुर्ऋताय पीतये इति पीतये परिः सुबानो गीरिष्ठाः
गिरिष्ठाः पवित्रे गिरिस्था इति गिरिस्थाः पवित्रे सोमाः सोमो अक्षाः अक्षारित्यक्षाः मदेषु सर्वधाः सर्वधा असि सर्वधा इति सर्वधाः असेत्यहसि त्वं विप्राः विप्रस्त्वं त्वं कविः कविर्मधु प्रजातं जातमन्धासः अन्धासगित्यन्धासः मदेषु सर्वधा असि तव विश्वे विश्वे सजोषासः सजोषासो देवासाः सजोषासगिति सजोषासः देवातः पीतिं पीतिमा आशत आशतेत्य आशत मदेषु सर्वधा असि आयः यो विश्वानि विश्वानि वार्या वसूनि वसूनि हस्तायोः हस्तायोर्दधे दध इति दधे मदेषु सर्वधा असि य इमे रोदासि इमे इति इमे रोदासि महि रोदासि इति रोदासि महि सं महि इति महि सं मातरे एव दोहाते मातरे वेति मातरा इव दोहात इति दोहाते मदेषु सर्वधा असि पर्यः यो रोदासि रोदासि उभे रोदासि इति रोदासि उभे सद्यः उभे इत्युभे सद्यो वाजेभिरर्षति अर्षतीत्यर्षति मदेषु सर्वधा असि स्वशुष्मे शुष्मे कलशेषु कलशेष्वापूनानः आपूनानः पुनानो अचिक्रदत् अचिक्रददित्यचिक्रदत् मदेषु सर्वधा असि यत्सोम सोमचित्रं चित्रमुख्यं मुख्यं दिव्यं पार्थिवं वसो वस्विति वसो तन्नाः नः पुनानः पुनान आभार भरेति भर युवं हि स्थः स्थस्वर्पति स्वर्पति इन्द्राः स्वःपति इति स्वाःपति इन्द्रश्च च सोमगोपहति गोपाति इति गोपहति ईशाना पिप्यतं धिजाः धिज इति धिजाः वृषा पुनानः पुनान आयुषस्तनयन् स्तनयन्नधि बर्हिषे बर्हिषे हरिः सन् योनिमासहतत् आसहतत् असतदित्यहसतत् आवसन्तधीतयाः धीतयो वृषभस्याधि अधिरेतहसि रेतसीति रेतहसि सूनोर्वत्सस्य मातराः मातर इति मातराः कुविद्वृषण्यन्तेभ्यः पुनानः पुरानो गर्भमादधात् आदधदित्यादधात् याः शुक्रं दोहते पजाः पज इति पजाः उपः शिक्षापतस्थुषाः अपतस्थुषो भियसम् अपतस्थुष इत्यपतस्थुषाः भियसमाधेहि आधेहि देहि शत्रुष्विति शत्रुषु पवमानविदाः रयमिति रयिम् निशत्रोः शत्रोः सोमवृष्ण्यम् वृष्ण्यन्नि निशुष्मम् शुष्मन्नि निवयाः वयस्तिर तिरेति तिर दूरे वा सतः सतो अन्ति वा वेति वा प्रकविः कविर्देववीतये देववीतयेभ्यः देववीतय इति देववीतये अव्यो वारेभिरर्षति अर्षतेत्यर्षति साह्वान् विश्वाः सह्वानिति सह्वान् विश्वा अभिस्पृधाः स्पृध इति स्पृधाः स हि स्मा जरद्रभ्य आवाजम् जरद्रभ्यजते जरद्रभ्याः आवाजम् वाजम् गोमन्तमिन्वहति गोमन्तमिति गोमन्तम् इन्वतेतीन्वहति पवमानः सहस्रिणमिति सहस्रिणम् परिविश्वानि विश्वानि चेतसा मृषसे पवासे मतीति मते सनाः
नः सोम सोमश्रवाः श्रवो विदः विदयते विदः अभ्यर्ष हर्ष बृहद् बृहद्यशाः यशो मघवद्भ्यः मघवद्भ्यो ध्रुवम् मघवद्भ्ययते मघवद्भ्यः ध्रुवम् रजिम् रजमिते रजिम् इषम् स्तोत्रभ्यः स्तोत्रभ्य आभार स्तोत्रभ्यजते स्तोत्रभ्याः आभार भरेति भर त्वम् राजे एव सुव्रतः राजे वेति राजा इव सुव्रतो गिराः सुव्रतगिरे सुव्रतः गिरः सोमाभिवेशिथ आविवेशिथ विवेशिथेति विवेशिथ पुनानो वह्ने वह्ने अद्भुत अद्भुतेत्यद्भुत सवह्नेः वह्नेरप्सु अप्सु दुष्टराः अप्सेत्यपत्सु दुष्टरो मृज्यमानः दुस्तरगिते दुस्तराः मृज्यमानो गभस्त्योः गभस्त्योरिति गभस्त्योः सोमश्चमूषु चमोषो सीदति सीदते सीदते क्रीडुर्मखः मखो नवम् हयः हयः पवित्रम् सोम सोम गच्छसि गच्छसीति गच्छसि बृहत्स्तोत्रे स्तोत्रे सुवीर्यम् सुवीर्यमिते सुवीर्यम् एते धावन्ति इन्दवः इन्दवः सोमा इन्द्राय घृष्वाजः घृष्वाज इति घृष्वाजः मत्सरासः स्वर्विदाः स्वर्विदगिते स्वविदाः प्रवृण्वन्तो अभियुजाः प्रवृण्वन्तगिति प्रवृण्वन्ताः अभियुजः सुष्वाजे अभियुजगित्याभियुजाः सुष्वाजे परिवोपिताः सुस्वाज इति सुस्वाजे परिवोपितगिते परिवः विदाः स्वयं स्तोत्रे स्तोत्रे वाजस्कृताः वजः कृतजते वजः कृताः वृथा क्रीडन्तः क्रीडन्त इन्दावः इन्दावः सधस्थम् सधस्थमिते सधस्थम् अभ्येकम् एकपित् इति सिन्धोरूर्मा व्यक्षरन् अक्षरन्नित्यक्षरन् एते विश्वानि वार्या पवमानासः पवमानास आशत आशतेत्या आशत हितान न तप्ताजः सप्ताजो रथे रथ इति रथे अस्मिन् पिशङ्गः विन्दवः इन्दवो दधा आता वेनमादिशे आदिशजत्यादिशे यो अस्मभ्यमरा अहवा अरावेत्यरा अहवा रभुर्न नवम् दधा आता केतमादिशे आदिशजत्यादिशे शुक्राः पवध्वमर्णः स अर्णसेत्यर्णहत एत उत्ये ऊङ्गित्यो त्ये अवीवशन् काष्ठाम् वाजिनो अक्रतेत्यक्रत सतः प्रासा आविशुः मतिमिते मतिम् एते सोमा आस आशवाः आशवो रथा आजिव रथ आजिवेति रथा आह इव प्रवाजिनाः वाजिनगिते वाजिनाः सर्गा सृष्टाः सृष्टा आहेषत अहेषतेत्याहेषत एते वाता आजिव वाता आजिवो रवाः वाता आजिवेति वाता आह इव उरवः पर्जन्यस्येव वृष्टजाः पर्जन्यस्येवेति पर्जन्यस्य इव वृष्टज इति वृष्टजाः अग्नेरिव भ्रमाः अग्नेरिवेत्यग्नेः इव भ्रमा वृथेति वृथा एते पूता विपश्चिताः विपश्चितः सोमा आसः विपश्चितगते विपहाचिताः सोमा आसो दध्या आशिरः दध्या आशिरजिति दधि आशिरः विपावि व्या आनशुः आनशुर्धिजाः धिज इति धिजाः एते मृष्टा अमर्त्याः
अमर्त्यास्तस्रवांसाः सस्रवांसो न सस्रवांसकृते सस्रवांसाः शश्रमः शश्रमरुतिः शश्रमः यक्षन्तः पथः पथो रजाः रज इति रजाः एते पृष्ठानि पृष्ठानि रोदासोः रोदासोर्विप्रयन्ताः विप्रयन्तो विप्रयन्तगते विप्रयन्ताः या आनशुः आनशुरित्या आनशुः उतेदम् इदमुत्तमम् उत्तमम् रजाः उत्तममित्युत्तमम् रज इति रजाः तन्तुम् तन्वानम् तन्वानमुत्तमम् उत्तममनु उत्तममित्युत्तमम् अनुप्रवताः प्रवत आशत प्रवत इति प्रवताः आशतेत्या आशत उतेदम् इदमुत्तमाय्यम् उत्तमायमित्युत्तमाय्यम् त्वं सोम सोमपणिभ्यः पणिभ्य आवसो पणिभ्य इति पणिभ्यः आवसो वसु गव्याणि गव्याणि धारयः धारय इति धारयः ततं तन्तुम् तन्तुमचिक्रतः अचिक्रतजित्यः चिक्रतः सोमा असृग्रम् असृग्रमाशवाः आशवो मधोः मधोर्मदस्य मदस्य धारहज धारयेति धारहज अभिविश्वानि विश्वानि काव्या काव्येति काव्या अनुप्रत्नासाः प्रत्नासा आजवाः आजवः पदम् पदम् नवीयः नवीयो अक्रमः अक्रमरित्यक्रमः ऋचे जहनन्त जनन्त सूर्यम् सूर्यमिति सूर्यम् आपः पमान पवमाननः नो भर भरार्यः अर्यो अद आशुषः अद आशुषो गजम् गजमिति गजम् हृदि प्रजावातीः प्रजापतिरिषाः प्रजापतिरिति प्रजावहतीः इष इतीशाः अभिसोमा आसः सोमा आस आजवाः आजवः पवन्ते पवन्ते मद्यम् मद्यम् मदम् मदमिति मदम् अभिकोशम् कोशम् मधुश्रुतम् मधुश्रुतमिति मधुश्रुतम् सोमो अर्षति अर्षति धर्नसिः धर्नसिर्दधानः दधान इन्द्रियम् इन्द्रियम् रसम् रसमिति रसम् सुवीरो अभिषस्तिपाः सुवीर इति सुवीराः अभिषस्तिपा इत्याभिषस्तिपाः इन्द्राय सोम सोमपवसे पवसे देवेभ्यः देवेभ्यः सधमाद्याः सधमाद्य इति सधमाद्यः इन्दो वाजम् इन्दो इतीन्दो वाजम् सिशाससे सिशाससेति सिशाससे अस्य पीत्वा पीत्वा मदानामिन्द्राः इन्द्रो वृत्राणि वृत्राण्यप्रते अप्रतेत्यप्रते जघन जघनत् जघनच्च च नो वितिनो प्रसोमा आसः सोमा आसो अधन्विषुः अधन्विषुः पवमानासः पवमानास इन्दवः इन्दाव इतीन्दावः श्रीणाना अप्सु अप्सु वृञ्जत अप्स्वेत्यपसु वृञ्जतेति वृञ्जत अभिकापाः गावो अधन्विषुः अधन्विषुरापाः आपो न प्रवता प्रवता यतीः प्रवतेति प्रवता यतेरिते यतेः पुनाना इन्द्रम् इन्द्रमाशत आशतेत्य आशत प्रपहपमान पवमान धन्वसे धन्वसे सोम सोमेन्द्राय इन्द्राय पातहपे पाताप इति पातहपे नृभिर्यतः नृभिरिति नृभिः यतो विनीयसे नीरस इति नीरसे त्वं सोम सोमनृमादहनः नृमादानः पवस्व नृमादानगिते नृमादहनः पवस्तु चर्षणि सहे चर्षणि सहयते चर्षणि सहे स्वस्निर्यः यो अनुमाद्याः अनुमाद्यजित्यानुमाद्याः इन्दो यत् इन्दो इतीन्दो यदद्रेभिः अद्रेभिः सुतः अद्रेभिरित्यद्रेभिः सुतः पवित्रम् पवित्रम् परिधावहसि परिधावसेते परिधावहसि परमिन्द्रस्य इन्द्रस्य धाम्ने धाम्न इति धाम्ने
पवस्व वृत्रहन्तम वृत्रहन्तमोक्थेभिः वृत्रहन्तमेते वृत्रहन्तम उक्थेभिरनुमाद्याः अनुमाद्यजत्यानुमाद्याः श्रुतिः पावकः पावको अद्भूतः अद्भूतयत्यद्भूतः श्रुतिः पावकः पावक उच्यते उच्यते सोमाः सोमः सुतस्य सुतस्य मध्वाः मध्व इति मध्वाः देवावीराघशंसः देवावीरिति देव अवीः अघशंसहेत्यघशंसः पवस्व दक्षसाधानः दक्षसाधानो देवेभ्यः दक्षसाधानचिति दक्षसाधानः देवेभ्यः पीतये पीतये हरे हर इति हरे मरुद्भ्यो वायवे मरुद्भ्यचिते मरुद्भ्यः वायवे मदाः मद इति मदाः पवहमानधिया धिया हितः हितो ओभि अभियोनिम् योनिम् कनिक्रदत् कनिक्रदति कनिक्रदत् धर्माणा वायुम् वायुमावीश आवीश विषेति विष संदेवैः देवैः शोभते शोभते वृषा वृषा कविः कविर्योनौ यो नावधि अधिप्रियः प्रिय इति प्रियः वृत्रः देववीतहमः वृत्रहेति वृत्राः देववीतामयते देववीतहमः विश्वा रूपाणि रूपाण्य आविशन् आविशन् पुनानः आविशन्नित्य आविशन् पुनानो याति याति हर्यतः हर्यत इति हर्यतः यत्रामृता आसः अमृता आस आसहते आसात यत्यासाते हर्षो जनयन् जनयन् गिराः गिरः सोमाः सोमः पवते पवत आयुषक आयुषगित्य आयुषक इन्द्रम् गच्छन् गच्छन् कविक्रातुः कविक्रातुरिति कविक्रातुः आपः वस्व पवस्व मदिन्तम मदिन्तम पवित्रम् मदिन्तमेतिः मदिन्तम पवित्रम् धारहजा धारहजा कवे कवयतिः कवे अर्कस्य योनिम् योनिमासतम् आसतमित्यासतम् तमः मृक्षन्त अमृक्षन्त वाजिनम् वाजिनामुपस्थे उपस्थे अदीतेः उपस्थयित्युपस्थे अदेतेरधि अधेत्यधि विप्रा आसो अन्व्या अन्व्या धिया धिजेति धिजा तङ्गावाः गावो अभि अभ्यानोषत अनोषत सहस्राधारम् सहस्राधारमक्षिहितम् सहस्राधारमिते सहस्राधारम् अक्षिहितमित्यक्षिहितम् इन्दुम् धर्तारम् धर्तारमादिवः आदिवः दिव इति दिवः तम् वेधाम् वेधाम् मेधया मेधया आह्यन् आह्यन् पवहमानम् पवहमानमधि अधिजवि जवेति जवि धर्णसिम् भूरिः धायसम् भूरिः धायसमिति भूरिः धायसम् तमह्यन् आह्यन् भुरिजोः भुरिजोर्धिजा धिया संवसानम् संवसानम् विवस्वातः संवसानमिति संवसानम् विवस्वातयति विवस्वातः पतिम् वाचः वाचो अदाभ्यम् अदाभ्यमित्यदाभ्यम् कंसानौ सानावधि अधि जामजाः जामजो हरिम् हरिम् हिन्वन्ति हिन्वन्त्यद्रेभिः अद्रेभिरित्यद्रेभिः हर्यतम् भूरिः चक्षसम् भूरिः चक्षसमिति भूरिः चक्षसम् तन्त्वा त्वा हिन्वन्ति हिन्वन्ति वेधसाः वेधसः पवहमान पवहमान गिरावृधम् गिरावृधमिति गिरावृधम् इन्दविन्द्राय इन्दो इतीन्दो इन्द्राय मत्सरम् मत्सरमिति मत्सरम् एष कविः कविरभिष्टोतः अभिष्टुहुतः पवित्रे अभिस्तोतयत्यभिस्तुहुतः पवित्रे अधि अधितोषते तोषत इति तोषते पुनानोघ्नन् घ्नन्नप अपसृधाः सृध इति सृधाः एष इन्द्राय इन्द्राय वायवे वायवे स्वर्जित् स्वर्जित्परि स्वर्जिदिति स्वहाजित् परिः सिच्यते सिच्यत इति सिच्यते
पवित्रे दक्षसाधानः दक्षसाधानगते दक्षसाधानः एष नृभिः नृभिर्वे नृभिर्तिनृभिः विनीयते नीयते दिवः दिवो मूर्धा मूर्धा वृषा सुतः सुतयते सुतः सोमो वनेषु वनेषु विश्ववित् विश्वविदिते विश्ववित् एष गव्युः गव्युरचिक्रदत् अचिक्रदत् पवमानः पवमानो हिरण्ययोः हिरण्ययुरिति हिरण्ययुः इन्दुः सत्राजित् सत्राजिदस्त्रतः सत्राजिदिति सत्राजित् अस्त्ररजित्यस्त्रतः एष सूर्येण सूर्येण हासते हासते पवमानः पवमानो अधिजपि जपेतिजपि पवित्रे मत्सरः मत्सरो मदाः मद इति मदाः एष शुष्मी शुष्म्याशिष्यतत् अशिष्यतदन्तरिक्षे अशिष्यतदित्याशिष्यतत् अन्तरिक्षे वृषा हरिः हरिरिति हरिः पुराण इन्दोः इन्दुरिन्द्रम् इन्द्रमा येत्या एष वाची वाची हितः हितो नृभिः नृभिर्विश्ववित् नृभिर्नृभिः विश्वविन्मनासः विश्वविदिते विश्ववित् मनासस्पतेः पतिरतिपतेः अव्यो वारम् वे विधावते धावते ते धावते एष पवित्रे अक्षरत् सोमाः सोमो देवेभ्यः सुतः सुत इति सुतः विश्वाधामानि धामान्याविशन् आविशन्नित्याविशन् एष देवः शुभायते अधियोनौ योनावमर्त्यः अमर्त्ययत्यमर्त्यः वृत्रः देववीतामः वृत्रहेति वृत्रः देववीतामयते देववीतामः एष वृषा कनिक्रदत् दशभिर्जामिभिः दशभिर्ते दशभिः जामिभिर्यतः जामिभिर्ते जामिभिः यत इति यतः अभिद्रोणानि धावति ते धावति एष सूर्यमरोचगत् पवमानो विचर्षणिः विचर्षणिर्विचर्षणिः विश्वाधामानि विश्वविदिते विश्ववित् एष शुष्म्यदाभ्यः अदाभ्यः सोमः पुनानो अर्षतेत्यर्षते देवावीराघशंसः देवावीरिति देव अवीः अघशंसहेत्यघशंसः प्रास्य अस्य धाराः अक्षरन् वृष्णः सुतस्यौजसा ओजसेत्योजसा अनुप्रभूषातः प्रभूषातगिति प्रभूषातः सप्तिम् मृडन्ति वेधसो गृणन्तः कारवो गिरेति गिरा ज्योतिर्जज्ञानमुक्ष्यम् उक्ष्या अमित्युक्ष्यम् स्वशः सोम सुसहेति सः सोमतानि ते पुनानाय प्रभुवसो इति प्रभुवसो वर्धा समुद्रमुक्ष्यम् उक्ष्या अमित्युक्ष्यम् वसोऽणि सञ्जयन् पवस्व सञ्जयन्निति साञ्जयन् पवस्व सोमधारहज धारतेति धारहज इनुद्वेषांसि सध्या अगिति सध्याक् रक्षासु सुनाः नो अरारुषः स्वनात् समस्य कस्याचित् चिदिति चित् निदो यत्र मुमुच्महे जते मुमुच्महे इन्दो पार्थिवम् इन्दो इति इन्दो पार्थिवम् रजम् दिव्यम् पवस्व धारहज धारयेति धारहज द्युमन्तम्
द्युमन्तमिति द्योमन्तम् शुष्ममाभार आभार भरेति भर प्रधारा आह धारा अस्य शुष्मिनाः शुष्मिनो वृथा पवित्रे पवित्रे अक्षरन्नित्यक्षरन् पुनानो वाचम् वाचहमिष्यति इष्यते ते एष्यते इन्दुर्हियानः हियानः सोत्रभिः सोत्रभिर्मृज्यमानः सोत्रभिरिति सोत्रभिः मृज्यमानः कनिकृतत् कनिकृतदिति कनिकृतत् इयर्ति वक्मम् वक्नमिन्द्रियम् इन्द्रियमिति इन्द्रियम् आनाः न शुष्मम् वृषाह्यम् वीरवन्तम् नृसह्यमितेन्द्रसह्यम् वीरवन्तम् पुरुस्पृहम् वीरवन्तमिते वीरावन्तम् पुरुस्पृहमिते पुरुस्पृहम् पवस्व सोमधारहज धारयेति धारहज प्रसोमाः सोमो अधिधारहज धारहज पवहमानः पवहमानो अशिष्यदित्याशिष्यदत् अभिद्रोणानि द्रोणान्यासदम् आसदमित्यासदम् अप्सुत्वा अप्स्वित्यभस्व मधोमत्तमम् हरिम् मधोमत्तममिति मधोमत्तमम् हरिम् हिन्वन्ति हिन्वञ्चत्रेभिः अद्रेभिरित्यत्रेभिः इन्दविन्द्राय इन्दो इति इन्दो इन्द्राय पीतये इति पीतये सुनोता मधोमत्तमम् सोमम् मधोमत्तममिति मधोमत्तमम् सोममिन्द्राय वज्रिणे वज्रिणे चारुम् शर्धाय मत्सरमिति मत्सरम् प्रसोमा आसः सोमा आस स्वाध्या अपवमानासः स्वाध्या अजति सुआध्याः पवमानासो अक्रमुरित्यक्रमः रयम् कृण्वन्ति चेतानमिति चेतानम् दिवस्पृथिव्याः पृथिव्या भवे इन्दो द्युम्नवर्धानः इन्दो इति इन्दो द्युम्नवर्धानगिति द्युम्नवर्धानः भवा वाजानाम् पतिरिति पतेः तुभ्यम् वाता अभिप्रियाः अभिप्रियस्तुभ्यम् अभिप्रियजित्याभिप्रियाः तुभ्यामर्षन्ति सिन्धाव इति सिन्धावः सोमवर्धन्ति ते महाः महजति महाः आप्य आयस्व समेतु ते विश्वतः सोमवृष्ण्यम् भवावाजस्य सङ्गते तुभ्यम् गावो घृतम् पयो बभ्रो दुदुह्रे बभ्रो इति बभ्रो दुदुह्रे अक्षीतमित्यक्षीतम् वरषष्ठे सानवीति सानवी स्वायुधस्येति आयुधस्य ते सतो भुवानस्य पते पजमिति पजम् इन्दो सखित्वम् इन्दो इति इन्दो सखित्वमश्मसि सखित्वमिति सखित्वम् उष्मसीत्युष्मसि प्रसोमा आसः सोमा आसो मदच्युताः मदच्युतश्रवासे मदच्युतगते मदाच्युताः श्रवासेनः नो मघोनाः मघोनगते मघोनाः सुता विदथे अक्रमः अक्रमरित्यक्रमः आदि ईम् धृतस्य योषाणः योषानो हरिम् हिन्वन्त्यद्रेभिरित्यद्रेभिः इन्द्राय पीतये इति पीतये आदि ईम् हंसो यथा गणम् विश्वस्यावीवशत् अवीवशन्मतिमिति मतिम् अत्यो न गोभिः रज्यते यत्यज्यते उभे उभे यत्युभे सोमावचाकाशत् अवचाकाशन् मृगः अवचाकाशदित्यवचाकाशत् मृगो न दक्तः तक्तो अर्षसि
सीरन् रतस्य योनिमा येत्य अभिगावः गावो अनोषत योषा जारमिहिप प्रियम् जारमिवेति जारम् इहिप प्रियमिति प्रियम् अगन्नाजिम् आजिम् यथा हितमिति हितम् अस्मे धेहि अस्मेजित्यस्मे देहि द्युमद्यशाः द्युमदिति द्युमत् यशो मघवद्भ्यश्च मघवद्भ्य इति मघवाद्भ्यः च मह्यम् च चेति च सनिम् मेधामुत श्रव इति श्रवाः प्रसोमा आसो विपश्चित इति विपश्चिताः अपान्न यन्त्योर्मजाः ऊर्मय इत्योर्मजाः वना आनि महिषा इवेति महिषाः इव अभिद्रोणा आनि बभ्रवः शुक्रा ऋतस्य धारयेति धारहजा वाजम् गोमन्तमक्षरन् गोमन्तमिति गोमन्तम् अक्षरन्नित्यक्षरन् सुता इन्द्राय वायवे वरुणाय मरुद्भ्य इति मरुद्भ्यः सोमा अर्षन्ति विष्णवे इति विष्णवे तिस्रो वाच उदीरते गावो मिमन्ति धेनवाः धेनवाः हरिरेति येति कनिक्रदति अभिब्रह्मीः अनोषत ऋतस्य मातरगिति मातराः मर्मृज्यन्ते दिवः शिशुमिति शिशुम् रायः चतुरोऽस्मभ्यम् सोम विश्वताः विश्वत इति विश्वताः आपावस्व सहस्रिण इति सहस्रिणाः प्रसोपानः सुबानो धाराजातनाः तनेन्दोः हिन्वानो अर्षतेत्यर्षते दृढावि व्योजसा ओजसेत्योजहत सुत इन्द्राय वायवे वरुणाय मरुद्भ्य इति मरुद्भ्यः सोमो अर्षति विष्णव इति विष्णवे वृषाणम् वृषाभिरिति वृषभिः यतम् शृण्वन्ति अद्रेभिरित्यद्रेभिः दुहन्ति शक्माना पज इति पजाः भुवद्ऋतस्य मर्ज्यो भुवदिन्द्राय मत्सर इति मत्सरः रूपैरज्यते हरिरिति हरिः ऋतस्य विष्टवम् दुहते वृष्णिः मातरः इति वृष्णिः मातरः चारु प्रियतमम् हविः प्रियतममिति प्रियतमम् हविरिति हविः एनमह्रूताः इमा गिरो अर्षन्ति सस्रुताः सस्रुत इति सस्रुताः धेनोर्वाश्रो अवीवशदित्यवीवशत् आनाः नः पवस्व धाराजा पवमान रयिम् पृथुमिति पृथुम् यया ज्योतिर्विदासी हितः नजति हितः इन्दो समुद्रमीङ्खज इन्दो इति इन्दो समुद्रमीङ्खज पवस्व समुद्रमीङ्खजेति समुद्राम् ईङ्खज पवस्व विश्वमेततेति विश्वम् एतज राजो धर्तानाः न ओजसेत्योजसा त्वजा वीरेण वीरवः वीरवोभिः वीरव इति वीरवः
अभिश्याम स्याम पृतन्यतः पृतन्यतगते पृतन्यतः क्षरानः नो अभिवार्यम् वार्यमिति वार्यम् प्रवाजम् वाजमिन्दोः इन्दोरिष्यति इष्यति सिषा आसन् वाजसाः सिषा आसन्निति सिषा आसन् वाजसा ऋषेः वाजसा इति वाजसाः ऋषिरितृषेः व्रताविधानः विधान आयुधा आयुधेत्यायुधा तङ्गेर्भिः गेर्भिर्वा आचमेङ्खजम् गेर्भिरिति गेभिः वाचमेङ्खजम् पूनानम् वाचमेङ्खजमिति वाचम् ईङ्खजम् पुराणम् वा आसयामसि वासयामसीति वासयामसि सोमम् जनस्य गोपहतिम् गोपातपिति गोपहतिम् विश्वो यस्य व्रते जनाः जनो दाधार धर्माणः धर्माणस्पतेः पतेरितिपतेः पुराणस्य प्रभुवासोरति प्रभुवासोः असर्जिरथ्याः रथ्यो यथा पवित्रे चम्बोः सुतः सुत इति सुतः काश्मन् वाजीनि न्यक्रमेत् अक्रमेदित्यक्रमेत् सवह्निः वह्निः सोमजाग्रविः जाग्रविः पवस्व देववीः देववीरति देववीः अतीत्यति अभिकोशम् मधुश्रुतमिति मधुश्रुतम् सनाः नो ज्योतिंषि पूर्व्यपवहमानवि विरोचय रोचगति रोचय क्रत्वे दक्षायनः नो हिन्विति हिनो शुम्भमानरतायुभिः रतायुभिर्मृज्यमानः रतयुभिरित्युदयोभिः मृज्यमानो गभस्त्योरिति गभस्त्योः पवते वारे अव्यये अव्यजयित्यव्यजे विश्वा दाशुषे वसु सोमाः सोमो दिव्यानि पार्थिवेति पार्थिव अन्तरिक्ष्येत्यन्तरिक्ष्य आदिवः पृष्ठमश्वयोः अश्वयर्गव्ययोः अश्वयरित्यश्वयोः गव्ययोः गव्ययरिति गव्ययोः रोहसीति रोहसि वीरयुः शवसः वीरयरिति वीरयोः शवसस्वते पत इति पते ससुतः पीतये वृषा सोमः पवित्रे अर्षतीत्यर्षति विघ्नन् रक्षांसि विघ्नन्निति विघ्नन् रक्षांसि देवयोर्ते देवयोः स पवित्रे विचक्षणो हरिः विचक्षणयते विचक्षणः हरिरर्षति धर्नसिरिति धर्नसिः अभियोनिम् कणिकृतति कणिकृतत् स वाजी रोचना दिवः पवमानो विधावति धावतीति धावति रक्षोहावारम् रक्षोहेति रक्षः वारामव्ययम् अव्यजमित्यव्यजम् अधिसानहवि सानावि पवमानो अरोचजतित्यरोचजत् जामिभिः सूर्यम् जामिभिरिति जामेभिः सूर्यम् सहेति सः सवृत्रः वृत्रहेति वृत्रः वृषाः सुतो वरिवोविददाभ्यः वरिवो विदते वरिवः विद अदाभ्ययत्यदाभ्यः सोमो वाजमिवासरत् वाजामिवेति वाजम् इव असरदित्यसरत् स देवः कविने एषितः इषितो ओभि द्रोणानि धावतीति धावति इन्दुरिन्द्राय इन्द्राय मह्मणा मह्मणेति मह्मणा
एष उस्यः ऊङ्गित्यो स्यवृषा वृषा रथाः रथोऽव्याः अव्यो वारे एभिरर्षति हर्षतेत्यर्षति गच्छन् वादम् सहस्रणमिति सहस्रणम् एतम् धृतस्य योषाणः योषाणो हरिम् हिन्वन्त्यद्रेभिः अद्रेभिरित्यद्रेभिः इन्द्राय पीतये इति पीतरे एतन्त्यम् हरिताः हरितो दशा मर्मृज्यन्ते अपस्युवाः अपस्युवयत्यपस्युवाः याभिर्मदा आय शुम्भात इति शुम्भाते येषस्यः स्यमानुषेषु मानुषीष्वाश्येनः आश्येनः श्येनो न विक्षसे एतते सीदते गच्छन् जारो न योषितपिते जोषितम् येषस्यः स्यमद्याः मद्यो रसाः रसोप चष्टे दिवः शिशोः शिशुरिति शिशोः वारमावीशत् अवीशदित्यवीशत् एतस्यः स्य पीतये सुतो हरिरर्षति धर्नसिः धर्नतिरिते धर्नसिः क्रन्दन् योनिमभिप्रियमिति प्रियम् आशुरर्ष हर्ष बृहन्मते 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 प्रियेण धाम्नेति धाम्ना यत्र देवा इति ब्रवन्निति ब्रवन् परिष्कृण्वन्ननिष्कृतम् परिगृण्वन्निति परिगृण्वन् अनिष्कृतम् जनाय अनिष्कृतमित्यनेः कृतम् जनाय यातयन्निशाः इष इतीशाः वृष्टिम् दिवः परिस्रव स्रवेति स्रव सुतये एति पवित्र आत्विषिम् त्विषिम् तथा आद ओजसेत्योजसा विचक्षानो विरोचगन् विचक्षानयते विचक्षानः विरोचगन्निते विरोचगन् अयम् सः स यः यो दिवःपरिरघुजामा पवित्रे रघुजामेति रघुजामा पवित्र येत्य सिन्धोरूर्मा यक्षारत् अक्षारदित्यक्षारत् आविव आसन् परावताः आविव आसन्नित्या विव आसन् परावतो अथो परावत इति परावताः अथो अर्वावताः अथो इत्यथो अर्वावतः सुतः अर्वावत इत्यर्वावताः सुत इति सुतः इन्द्राय सिच्यते मधो मध्विति मधो समीचीना अनोषत समीचीना इति समीचीनाः अनोषत हरिम् हिन्वन्त्यद्रेभिः अद्रेभिरित्यद्रेभिः यो न आवृतस्य सीदतेति सीदत पुनानो अक्रमीदभिविश्वाः विश्वामृधाः मृधो विदर्शनिः विदर्शनिः शुम्भन्ति विप्रम् धीतिभिः आयोनिम् योनिमरुणः अरुणो रोहद्गमदिन्द्रम् वृषा सुतः सुत इति सुतः ध्रुवे सदहसि सीदति नूनाः नो रजिम् महामिन्दोस्मभ्यम् इन्दो इति इन्दो अस्मभ्यम् सोम विश्वताः विश्वत इति विश्वताः आपः पवस्व सहस्रणमिति सहस्रणम् विश्वा सोम पवमानद्युम्नानि इन्दवाभार इन्दो इति इन्दो आभार भरेति भरा विदाः सहस्रणीरिषाः इष इतीशाः सनाः नः पुनान आभार
आभर भररयिम् रजिम् स्तोत्रे स्तोत्रे सुवीर्यम् सुवीर्यमिति सुवीर्यम् जरुतुर्वर्धजा वर्धजा गिराः गिर इति गिराः पुनान इन्दो इन्दवाभर इन्दो इति इन्दो आभर भरसोम सोमद्विबर्हासम् द्विबर्हासम् रजिम् द्विबर्हासमिति द्विबर्हासम् रजिमिति रजिम् वृषन्निन्दो इन्दो नः इन्दो इति इन्दो न उक्ष्यम् उक्ष्या अमित्युक्ष्यम् प्रये ये गावाः गावो न भूर्णाजः भूर्णाजस्त्वेषाः त्वेषा अजासाः अजासो अक्रामुः अक्रामुरित्यक्रामुः भन्तः कृष्णाम् कृष्णामपत्वचम् त्वचमिति त्वचम् सुमितस्य मनामहे मनामहेति अतिसेतुम् सेतुम् दुराव्यम् दुराव्या अमिते दुः आव्यम् साह्वाम् सोदस्युम् सह्वाम् सयुते सह्वाम् सः दस्युमव्रतम् अव्रतमित्यव्रतम् शृण्वे वृष्टेरिव वृष्टेरिव स्वनः वृष्टेरिवेति वृष्टेः इव स्वनः पवमानस्य शुष्मिनाः शुष्मिन इति शुष्मिनाः चरन्ति विद्युताः विद्युतो दिवि विद्युदयते विद्युताः दिवेति दिवि आपवस्व पवस्व महीम् महीमिषम् इषम् गोमात् गोमादिन्दो गोमरति गोमात् इन्दो हिरण्यवत् इन्दो इति इन्दो हिरण्यवदिति हिरण्यवत् अश्वावद्वाजावत् अश्ववदित्यश्ववत् वाजावत् सुतः वाजावदिति वाजवत् सुतजते सुतः तपः पस्व पवस्व विचर्षणे विचर्षण आमहि विचर्षण इति विचर्षणे आमहि मही रोदासी मही इति मही रोदासी प्रण रोदासी इति रोदासी प्रणेति प्रण उषा सूर्याः सूर्यो न रश्मिभिः रश्मिभिरते रश्मिभिः परीणः न शर्मयन्त्या शर्मयन्त्या धाराया शर्मयन्त्येति शर्मयन्त्या धाराया सोम सोम विश्वताः विश्वत इति विश्वताः सरा रसेव रसेव विष्टपम् रसेवेति रसा इव विष्टपमिति विष्टपम् जनयन् रोचना रोचना दिवः दिवो जनयन् जनयन् अप्सु अप्सु सूर्यम् अप्स्वित्यप्सु सूर्यमिति सूर्यम् वसा नो गाः गा अपः अपो हरिः हरिरिति हरिः एष प्रत्नेन प्रत्नेन मन्माना मन्माना देवः देवो देवेभ्यः देवेभ्यस्परि परीति परि धाराया पवते पवते सुतः सुत इति सुतः वावृधानाय तूर्वाये ववृधानायेते ववृधानाय तूर्वाये पवन्ते पवन्ते वाजसातये वाजसातय इति वाजसातये सोमाः सहस्रपाजसः सहस्रपाजस इति सहस्रपाजसः दुहानः प्रत्नम् प्रत्नमित् इत्पजाः पयः पवित्रे पवित्रे परिशिच्यते सिच्यत इति सिच्यते क्रन्दन् देवान् देवान् अहतीजनत् अजीजनदित्यहतीजनत् अभिविश्वानि विश्वानि वार्या वार्याभिः अभिदेवान् देवान् ऋतावृधाः ऋतवृधगित्कृतवृधाः सोमः पुनानः पुनानो अर्षति अर्षतीत्यर्षति गोमन्नः गोपदति गोमहत् नः सोम सोमवीरवत् वीरवदश्व अहवत् वीरवदति वीरवत् अश्वावद्वाजावत् अश्ववदित्यश्ववत् वादवत् सुतः वाजावदति वाजवत् सुत इति सुतः पवस्व बृहतीः बृहतीर्षाः इष इतीशाः यो अत्या इव मृज्यते अत्या इवेत्यत्याः इव मृज्यते गोभिः गोभिर्मदा आय मदा आय हर्यतः हर्यत इति हर्यतः तङ्गीर्भिः गीर्भिर्वासयामसि गीर्भिरिति गेहिभिः वासयामसीति वासयामसि तन्नाः नो विश्वाः
विश्वा अवस्युवाः अवस्युवो गिराः गिरः शुम्भन्ति पूर्वथेते पूर्वथा इन्दुमिन्द्राय इन्द्राय पीतरे पीतय इति पीतये पुनानो याति हर्यतः सोमो गीर्भिः परिष्कृतः गीर्भिर्ते गेहिभिः परिकृत इति परिकृतः विप्रस्य मेध्य अतिथेः मेध्य अतिथेरिति मेध्य अतिथेः पवमानविदाः विदारयम् रजमस्मभ्यम् सोमसुश्रियम् सुश्रियमिति सुश्रियम् इन्दो सहस्रावर्चसम् इन्दो इति इन्दो सहस्रावर्चसमिति सहस्रावर्चसम् इन्दुरत्याः अत्यो न वाजसृत् कनिक्रन्ते वाजसृदिति वाजसृत् कनिक्रन्ति पवित्रे पवित्र एत्या यदक्षाः अक्षारति अतिदेवयोः देवयुरति देवयोः पवस्व वाजासादये विप्रस्य वाचः सातज इति वाचः सातजे विप्रस्य गृणतो वृधे वृध इति वृधे सोमरास्व सुवीर्यमिति सुवीर्यम् हरिः ओम् इति षष्ठाष्टके अष्टमोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றதான இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ் சமஸ்கிருதம் மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ் சமஸ்கிருதம் தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விடயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்களுக்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய் ஜெய் சங்கரா.